रेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेवम् पुलाभरणम् तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुभुर्विदधती वदने मुरारेः प्रेमत्रप प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेय सामे श्रियम् दिशतु संभवाया मेलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्म न्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालया कालाम् मुदालि धाराधरे स्फुरति यातडिदङ्गनेव मातुः समस्त जगताम् महनीय मूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तम् पदम् प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत् तदिह मन्थरमीक्षणार्थम् मन्दालसं चमकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकम् रविद्विषोऽपि इन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि ययादयाद्रदृष्ट्या त्रिविष्टपपदम् सुलभम् लभन्ते दृष्टिः प्रहृष्टकमलोदर पुष्टिम् कृषिष्टमम पुष्करविष्टरायाः दद्याद्दयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशो विषण्णे दद्याद्दयानुपवनो द्रविणाम्बुधारा स्मिन्न किञ्चन विहङ्गशिशौ विशन्ये दुष्कर्म घर्ममपनीयचिराय दूरम् नारायणप्रणयिनी नय नाम गीर्देव देति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभे संस्थितायै तस्यै नमत्रिभुवनैकगुरोस्तरुण्ये श्रुत्यै नमोऽस्तु शुभ फल प्रसूति प्रत्यै नमोऽस्तु रमणीय गुणागवायि शक्यै नमोऽस्तु शतपत्र निकेतनाय पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभाये नमोस्तु नालीकनिवाननाय नमोऽस्तु जन्मभूम्यै नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाये नमोऽस्तु नमोस्तु माम्बुजपीठिकायै नमोऽस्तु भूमण्डल नायिकायै नमोऽस्तु देवादिदयापरायै नमोस्तु शारदायुरवल्लभायै नमोऽस्तु देवी भृगुनन्दनायै नमोऽस्तु विष्णुरुरसि स्थितायै नमोऽस्तु लक्ष्मी कमलालयायै श्रीकमले क्षणै नमोऽस्तु भूजे भुवन प्रसूत्ये नमोऽस्तु देवादिभिरचिताय नमोस्तु नन्दात्मज वल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि विभवानि सरोहाक्षी दुरितो दुरितोद्धरणोद्यतानि मामेव मातरनिशौकर यतु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वाम् मुरारि भजे सरसि जनिलये सरोजहस्ते धाडत माम् शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनाज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् भगवती हरिवल्लभे माये त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्धस्तिभिक्कनकुम्भमुखावसृष्टस्वर्वा हि विमलचारु जलप्लुताङ्गी प्रातर्नमामि जगताम् जननी अशेषलोकाधिना छगृहिणी अमृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वम् करुणा पूरतरङ्गितैरपाङ्गी अवलोकय प्रथमम् पात्रम् अकृत्रिमम् दयायाः सुवर्ति य सुरिरमुभिरर्वम् त्रयीमयी त्रिभुवनमातरम् रमा गुणाधिक गुरुतरभाग्यभागिनः भावसिते भुवि बुधभाविता